आर्यभटीयस्यायम् अष्टमो भागः। अस्मिन् भागे अपक्रमः नरप्रमाणम् इति विषयद्वयं पश्यामः। भापक्रमो ग्रहांशाः शशिविक्षेपोपमण्डलात् झार्धम् शनिगुरुकुजखगार्धम् भृगुबुधखाश्चाङ्गुलो गहस्तो न। अयं श्लोकः वर्तते आर्यभटीयस्य गीतिकापादस्य अष्टमः श्लोकः। भापक्रमो ग्रहांशाः शशिविक्षेपोपमण्डलात् झार्धम् शनिगुरुकुजखगार्धम् भृगुबुधखा चांगुलो घहस्तो न इति एवं प्रकारेण पञ्चधा श्लोकस्य विभाजनं कुर्मः। तत्र प्रथमो भागः वर्तते भापक्रमो ग्रहांशाः। भा ग्रहांशाः अपक्रमः। भा इत्यस्य संख्या वर्गे वर्गाक्षराणि अवर्गे अवर्गाक्षराणि कात् ङौ यः इति यः श्लोकः आचार्येण प्रदत्तः गीतिकापादे यत्र च यः अङ्कविन्यासः आचार्येण प्रदर्शितः तदनुगुणं भा इति अक्षरस्य चतुर्विंशतिसंख्या भवति। अर्थात् चतुर्विंशति अंशाः ग्रहाणाम् अपक्रमः। अस्यायमर्थः मध्यभागात् मध्यभागो नाम नाडीमण्डलं नाडीमण्डलात् ग्रहाः चतुर्विंशति अंशान् अपक्रमन्ति अपयान्तीति वा। अर्थात् तेषां सूर्यादीनां ग्रहाणां परमः अपक्रमः क्रांतिः अर्थात् उत्तरे दक्षिणे च नाडीमण्डलात् तेषां तिरश्चीनता चतुर्विंशति अंशं यावत् भवति इति आचार्यस्य आशयः। शशिविक्षेपोपमण्डलात् झार्धम् शशिनः विक्षेपः अपमण्डलात् झार्धम् अत्र विक्षेपो नाम क्रान्तिवृत्तात् भिन्ने मार्गे चलन्तः ग्रहाः तस्मात् दक्षिणोत्तरम् अन्तरमपि प्राप्नुवन्ति। अर्थात् अपमण्डलात् दक्षिणे उत्तरे च किञ्चित् दूरं तावत् क्षिप्ताः भवन्ति। एषा परिभाषा विक्षेपस्य परिभाषा सूर्यसिद्धान्तादिग्रन्थेषु स्पष्टतया पश्यामः। अत्र गीतिकापादे आचार्यस्य मुख्यमुद्देश्यं तावत् प्रमाणकथनमेव वर्तते। कस्य कोत्र कियत् प्रमाणं भवति इति अतः अग्रे अग्रे यथा सौकर्यं यथा स्थानं परिभाषाः अपि अस्माभिः द्रष्टुं शक्यन्ते। अत्र शशिनः विक्षेपः कस्मात् भवति अपमण्डलात् अत्र आचार्यस्य पदप्रयोगेनैव तस्य ज्ञानं भवति। सः विक्षेपः अपमण्डलात् जायमानः सः विक्षेपः कति प्रमाणिकः भवति इत्यत्र वदति आचार्यः झार्थम् अर्थात् क्रान्तिवृत्तादपनयनं चन्द्रस्य अधिकाधिकं कियद् भवितुमर्हति झार्थं झ इत्यनेन नव एवं तस्य अर्थं नाम सार्ध चत्वारि अंशाः। शशिविक्षेपोपमण्डलात् झार्थम्
अग्रे वर्तते शनि गुरु कुज खकगार्थम, शनि गुरु कुजानाम किम खकगार्थम विक्षेपाः क्रमशः किम भवन्ति खा का गा अर्धम भवन्ति, अर्थात खार्धम शने हैं, अर्थात एकम कार्धम गुरोः, अर्थात केवलम त्रिंशत् कलाः, गार्धम कुजस्य अर्थात सार्ध एकम तावत् अंशः इति शनि गुरु कुज खकगार्धम। अग्रे वदति भृगु बुध खा, अत्र पृथक्तया वदति भृगु बुधयोः पृथक्तया वदति आचार्यः, शनि गुरु कुजैः सह न वदति, तस्य बहवः पक्षाः भवन्ति। एकस्तावत् पक्षः विक्षेपानयनं, विक्षेपस्य स्पष्टीकरणं, शरसाधनं, स्पष्टक्रान्तिसाधनं वा शनिगुरुकुजानां पृथक् भृगुबुधयोः पृथक् च भवति, तत्र स्वरूपस्य विभेदः वर्तते, साधने विभेदः वर्तते, अतः अत्र आचार्यः पृथक्तया वदति भृगुबुधयोः विक्षेपस्य मानं किं भवति खा नाम अंशद्वयं भवति। अन्ते वर्तते अत्र पूर्वं तावत् ग्रहांशाः इति एकः शब्दः यः प्रदत्तः वर्तते, तत्र ग्रहाणाम् अपक्रमांशाः विक्षेपांशाश्च अंशादिषु प्रोक्तमिति ज्ञेयम्। अत्र ग्रहांशाः इति यः शब्दः दत्तः वर्तते, तत्र ग्रहाणाम् अंशाः सर्वेषामपि चतुर्विंशतिपर्यन्तं न भवति, अर्थात् अधिकाधिकं चतुर्विंशतिः भवति, यतोहि सूर्यस्य तावान् भवति इति चिन्तयितुं शक्यते। तर्हि अंशशब्दस्य स्पष्टतया विलक्षणतया किमर्थं प्रयोगः कृतः इत्युक्ते, अत्र ये सङ्ख्याः उच्यन्ते ते योजनादिषु वा कलादिषु वा नोक्तं वर्तते, अंशादिमाने ग्राह्यमिति स्पष्टयितुमेव आचार्येण ग्रहांशाः इति शब्दः प्रयुक्तः। अन्ते वर्तते श्चाङ्गुलो घहस्तो न, न अर्थात् पुरुषः, पुरुषस्य किं प्रमाणं भवति, यतोहि पूर्वस्मिन् श्लोके आचार्येण नृशिलायोजनम् इत्यत्र योजनस्य प्रमाणकथने नरस्य प्रयोगः, एतावान् नराणां यद्मानं वर्तते तद् एकं योजनं भवति इति तत्र उक्तं वर्तते। तत्र वस्तुतः पुरुषस्य किं प्रमाणं भवति इति आचार्येन नोक्तं, तदेव स्पष्टयति अस्मिन् श्लोके श्चाङ्गुलो घहस्तो न, न पुरुषः, तस्य मानं किं भवति, श्च अङ्गुलः घहस्तः, सः पुरुषः घहस्तः श्च अङ्गुलः च वर्तते। श्चाङ्गुलो नाम श्च इत्यस्य अङ्कविन्यासवशात् पश्यामश्चेत् सा च इति अक्षरद्वयं वर्तते अस्मिन् संयुक्ताक्षरे, वर्गाक्षर अवर्गाक्षरयोः अत्र सङ्घातः वर्तते, संयुतिः वर्तते, अतः तेषां पृथक्तया एव अङ्कसाधनं भवति। वर्गाक्षरं वर्गे अवर्गाक्षरम् अवर्गे स्थापयामश्चेत् षण्णवतिः, अर्थात् कति अङ्गुलाः स्च इत्यनेन षण्णवत्यङ्गुलाः, घा इत्यस्य अङ्कः भवति चत्वारि, अर्थात् घहस्तः, अर्थात् पुरुषस्य प्रमाणं किं वर्तते, घहस्तः श्चाङ्गुलः पुरुषः, अर्थात् चत्वारि हस्ताः षण्णवत्यङ्गुलाश्च तस्य पुरुषस्य प्रमाणं भवति। सोऽयं पुरुषः चतुर्हस्तः
षण्णवत्यङ्गुलश्च। पुनः नवमे श्लोके अग्रिमे भागे मिलिष्यामः।